रमेशगणेशैव विघ्नस्य नयति वक्रतुण्डं महाकायं कोटिशतं समप्रभं देवहं सर्वकार्येषु सर्वदा पुष्पं चरचारमूर्ति एकुञ्जं तनयावहन्तं हे विप्रदामं नरमुक्तिदाता निराश्रयमां जगदीशरक्षं निराश्रयमां जगदीशरक्षं निराश्रयमां जगदीशरक्षं वीरापतिजां वल्लभासुदेवं ब्रह्माण्डकारीं प्रणतां दुरात्मं दुःखं समीरसर्पं निराश्रयमां जगदीशरक्ष निराश्रयमां निराश्रयमां जगदीशरक्ष महाप्रभो पंसदशानारे प्रापुत्रयतां हितशीतरश्मि कसिन्धु निरा।